गोविन्द ॐ तत्सत्। अद्य ब्राह्मणो द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वताख्या मन्वन्तरे अष्टविंशति कलियुगस्य प्रथम सन्ध्यायां ब्रह्मणो विंशतो वर्तमानायां 40 उत्तर 500 गौराब्दे उत्तरायणे ग्रीष्म ऋतौ मधुसूदन मासे गौरपक्षे मेषराशिस्थिते भास्करे चतुर्दशी तिथौ पूर्वारान्वितायां चित्रनक्षत्रसंयुतायां भूमण्डले जम्बूद्वीपे भारतवर्षे भारतखण्डे मेरीभूतस्य सुमेरोर्दक्षिणे लवणार्णवस्योत्तरे कोणे गङ्गायाः पूर्वभागे श्रीमायापुरधाम्नि श्री विग्रह ब्राह्मण वैष्णव वाणी सन्निधौ श्री श्री राधा माधव पीठार्थं श्री श्री पंचतत्व श्री श्री प्रहलाद नरसिंह श्रील प्रभुपाद पीठार्थं लक्ष्मी होमं वयं करिष्यामहे। ॐ तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्राशो विपन्नगो जागृभागं सस्समिन्दते विष्णोर्यत्परमं पदम्। ॐ शान्ति शान्ति शान्तिः। Hare Krishna. Today is 30th April. Yajna Yajamans are there. I am going to list up the Yajaman names. Akshayananda Das, Jagan Mohan Salvan, Ketin Kakadia, Tirtha Jaya Krishnan, Pinaki Das, Rohini Ganguly Mataji, Elan Avirna, Deena Balaga Damodara Das, Muthulingam Subramanian, Usha Chaudhary, Madhu Priya and Vaigunda Raman, Narendra Kumar, Raoji Bhai Patel, Rohit Ramdin, Ashish Shetty, Prem Kumari Veeraraghavan, Satsang Ananda, Sandeep Aima, Pritesh Shah, Divya Brajeshwar Das, Avi Janardhan family, Satyavel Prabhu, Lavanya, Saurav Kumar, Anjal Gupta, Santosh Pramani, Agni Sapta Abhijit, Nitin Chauhan, Sri Vrinda Devi Dasi, Jhanavi Kshetra Devi Dasi, Gaurav Vigraha, Durmila Shah, Rajiv Kohli, Arun Chandra Das, Satyabhama Mahashini Devi Dasi, Dushyant Kohli, Balak Kohli, Madhavi Kohli, Radha Kohli, Rajrani Tejana, Jayaram Shani, Chinmaya Devi, Kiran Shani, Vikul Patel, Dajiban Patel, Ketan Patel, Narayana Patel, Eli Patel, Shivan Patel, Savitri Gaur, Ramapriya Gaur, Dhumila Vishesar, Sri Rup Jana and Adi Patak Jana. Oh, this is okay. Vikul Patel, Raj Rani Tejas, Bhagirathi Krishna Swami, Krishnamayi Devi Dasi, Kunal Ashok Meenalochani, Ajit Chaudhary, Ratna Gaur Das, Chandan Kumar, Saur Kumar Nunia, Gaur Vigaga, Jahnavi Chaitra Devi Dasi, Arka Kundu. Hare Krishna. अथ वैष्णवनामाग्न्यावाहन। ॐ वैष्णवनामाग्नेयः गच्छ अग्ने त्वं वैष्णवनामासि श्रीविष्णोस्ते जय रायम्। ॐ कृष्णानन्द मुकुन्द माधव हरे गोविन्द वंशीमुख श्री गोपी जनवल्लभ श्री भक्त प्रियच्युता भक्त प्रेम वशक्रिया फलरसानन्दैकदीनाचरे राधाकान्त दुरन्त संसिति हरे त्याख्याहि दिव्ये सदा। ॐ तद्विष्णो। परमं पदकं सदा पश्यति सूरयः दिवेव चक्षुराततम् तद्विप्रासो विपन्नवो जागृभागं शस्यमिन्दते विष्णोर्यत्परमं पदम्। ॐ विष्णो वै सच्चिदानन्दगणः कृष्ण आदिपुरुषः कृष्ण पुरुषोत्तमः विष्णो हाहु परमादिमूलम् कृष्णः सर्वैकार्यः कृष्णपाशं क्रीडाधीश मुखप्रभु पूज्यः विष्णो नादिस्तस्मिन् अजान्तान्तर्बाह्ये यन्मङ्गलं तल्लभते कृति। ॐ अग्निं दूतं पुरोदाजे हव्यवाहमुपब्रुवे देवा इहैवायमितरो जातवेदा देवेभ्यो हव्यं वहतु प्रजानन्। ॐ इदं विश्वविचक्रमे देहानि दधे पदं समोणमस्य मार्गं सुरे। ॐ तन्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवेव चक्षुरानतम् तद्विप्रासो विपण्यवो जागृवागं सत्समिन्धने विष्णोर्यत्परमं पदम्। ॐ शान्ति शान्ति शान्तिः। अथ भूमि जप। ॐ इदं भूमे भजामहे इदं भद्रं सुमङ्गलं परासपत्नं बाधस्व अन्येषां विन्दते धनम्। ॐ एको देव प्रदिशो सर्वाः पूर्वो जातः सौगर्भे अन्तः स एव जातस्य जानिष्यमानः प्रत्यञ्जनास्तिष्ठति सर्वतो मुखः। तृणादिशोधन। ॐ इमं स्तोमम् अनहते जातवेदसेरदा विवसं हेमामनीषया भद्राहिणः प्रमादिरस्य संसद्यग्ने सख्ये मारीषामा वयं तव। ॐ हरामेमं घृणवाहरिंषेणे चितयन्तः पर्वणा पर्वणा वयं जीवातावे ब्रदरान् सादयाधियोग्ने सख्ये मारीषामा वयं तव। ॐ शकेम त्वा समिधं साधयाधियस्ते देवाः विरानन्द्याहूतम् आदित्यानावहनान्युष्मस्यग्ने सख्ये मारीषामा वयं तव। ॐ शान्ति शान्तिः। सत्य निवेदन। ॐ एतन्महाप्रसाद नैवेद्यादि। ॐ पूर्वस्यां श्रीनारदाय स्वाहा। ॐ मध्येयां श्रीकपिलदेवाय स्वाहा। ॐ यामे श्रीपार्वताय स्वाहा। ॐ नैत्यां श्रीभीष्मदेवाय स्वाहा। ॐ प्रतीच्यां श्रीशुकदेवाय स्वाहा। ॐ वायव्यां श्रीधर्माय स्वाहा। ॐ उदीच्यां श्रीसदाशिवाय स्वाहा। ॐ ऐशान्यां श्रीप्रह्लादाय स्वाहा। ॐ ऊर्ध्वं श्रीब्रह्मणे स्वाहा। ॐ अनं श्रीकविराजाय स्वाहा। ॐ पवित्रे वैष्णव्यौ ॐ विष्णोर्मनसा पूतिष्ठः ॐ देवो वत्सवितोत्पुनत्वचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। ॐ घृतवाती भुवनानाम् अभिश्रियोर्विपृथिवीमादुदुगे सुपेशासा या वा पृथिवी वरुणस्य धर्माणा विश्वाविते अजरे भूरिरेतसा। ॐ घृतं वेदपावानं पिबतोषं भवतापालं पिबतान्तरिक्षस्य हविरासि स्वाहा। ॐ दिश प्रदिश आदिशो विदिश उद्दिशो दिव्य स्वाहा। ॐ तेजोऽसि शुक्रमस्यामृतामसि राम रामासि प्रियं देवानामनादृष्टं देवयानमसि। ॐ अनन्तानुमन्यस्व ॐ अच्युतानुमन्यस्व ॐ सरस्वतेऽनुमन्यस्व ॐ प्रभो निरुद्ध प्रशोभयज्ञं प्रशोभयज्ञपातिं पराय पाता सर्वभूतस्तक्के तपुक्केतं न पुनातु वागीशो वाचं नश्यदतु। ॐ भूर्भुवस्सरो महान्तं विरूपाक्षं त्वमात्मना प्रपद्ये भागवत विरूपाक्षोऽसि तस्य देशय्यापर्णे जगान्तरिक्षे निर्मितं हिरण्मयं तद्देवानां हृदयानि अयस्मये कुम्भिन्तः सन्निहितानि तानि बलवृक्षबलसत्सरक्षतो प्रमणीयनिशताः तत्सत्यं यत्ते द्वादश पुत्राः ते त्वा संवत्सरे संवत्सरे कामसेन यज्ञेन याजयित्वा पुनर्ब्रह्मचर्यमुपयन्ति। त्वं देवेषु ब्राह्मणोऽसि अहं मनुष्येषु ब्राह्मणो वै ब्राह्मणमुपधावति उपत्वा धावामि जपन्तं मां प्रतिजापीः कुर्वन्तं मां प्रतिघासीः कुर्वन्तं मां प्रतिघासीः त्वां प्रपद्ये त्वया प्रसूता इदं कर्म करिष्यामि। तन्मे राध्यतां तन्मे समृध्यतां तन्मे उपपद्यतां समुद्रो मा विश्वविशाः ब्रह्मानुजानातु ऋतो मा विश्ववेदाः ब्रह्मणपुत्रोऽनुजानातु त्वात्रो मा प्रचेताः मैत्रावरुणोऽनुजानातु तस्मै विरूपाक्षाय दन्तञ्जये समुद्राय विश्वविचसे रुधाय विश्ववेदसे स्वात्राय प्रचेतसे सहस्राक्षाय ब्रह्मणपुत्राय परमभागवतोत्तमाय नमः। ॐ तपश्च तेजश्च श्रद्धाश्च रीश्च सत्यं च क्रोधश्च त्यागश्च दितिश्च धर्मश्च सत्त्वं च वाक्चमनश्चात्मा च ब्रह्म च तानि प्रपद्ये तानि मामवन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ भूर्स्वाहा इदं विष्णवेदं नमः। ॐ भुवः स्वाहा इदमच्युताय इदं नमः। ॐ स्वस्वाहा इदं नारायणाय इदं नमः। ॐ भूर्भुवः स्वाहा इदमनन्ताय इदं नमः। Hare Krishna Mahamantra Japa. We request all the devotees to chant one round of the Mahamantra. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram Ram, Hare Hare. अतः पुरुष सूक्त होम मूलमंत्र अस्ति इदं नरसिंहाय इदं नमः। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् स्वाहा। इदं नरसिंहाय इदं नमः। ॐ पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्यैषाणः यदन्नेनाविरोहति स्वाहा। इदं नरसिंहाय इदं नमः। ॐ एतावानस्य महिमा अतो ज्यायागच्छ पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि स्वाहा। इदं नरसिंहाय इदं नमः। ॐ त्रिपादोर्भौदरि पुरुषः पादोऽस्येह भवान् पुनः ततो विश्वं व्यक्रामत् शासनानशनेऽपि स्वाहा। इदं नरसिंहाय इदं नमः। ॐ तस्मात् विराट् जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः स्वाहा। इदं नरसिंहाय इदं नमः। ॐ यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाच्यम् ग्रीष्म हिमः शरद्धविः स्वाहा। इदं नरसिंहाय इदं नमः। ॐ सप्तास्यासन्वहृदयः त्रिसप्त समिदकृताः देवाय यज्ञं तन्वानाः अवधन् पुरुषं पशुं स्वाहा। इदं नरसिंहाय इदं नमः। ॐ दैयज्ञं बर्हिषि प्रोक्षण्य पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये स्वाहा। इदं नरसिंहाय इदं नमः। ॐ तस्मात् यज्ञात् सर्वहुतः संभृतं पृषदाज्यं पशूगंस्तागंश्चक्रे वायव्यान् आरण्यान् ग्राम्यश्चये स्वाहा। इदं नरसिंहाय इदं नमः। ॐ तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत स्वाहा। इदं नरसिंहाय इदं नमः। ॐ तस्मादश्वाजायन्त ये चो भयादतः अजज्ञिरे तस्मात् तस्माज्जाता अजावयः स्वाहा। इदं नरसिंहाय इदं नमः। ॐ यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु पादावुच्येते स्वाहा। इदं नरसिंहाय इदं नमः। ॐ ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ओरोदरस्य यद्वैषः पद्भ्यां शूद्रो अजायत स्वाहा। इदं नरसिंहाय इदं नमः। ॐ चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत चाग्निश्च प्राणात् वायुरजायत स्वाहा। इदं नरसिंहाय इदं नमः। ॐ नाभ्यानासीदन्तरिक्षं शेषाद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागमकल्पयन् स्वाहा। इदं नरसिंहाय इदं नमः। ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदने यदास्ते स्वाहा। इदं नरसिंहाय इदं नमः। ॐ धाता पुरस्ताद्यमुदच्चहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते स्वाहा। इदं नरसिंहाय इदं नमः। ॐ यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः स्वाहा। इदं नरसिंहाय इदं नमः। ॐ स्वाहा इदं विष्णवे इदं नमः। ॐ भव स्वाहा नमच्युताय इदं नमः। ॐ स्वस्वाहा इदं नारायणाय नमः। ॐ भूर्भुवः स्वाहा नमनन्दाय नमः। अथ श्री सुक्त होम मूल मंत्र अस्ति इदं श्रियै इदं नमः। हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा। इदं श्रियैदं नमः। ॐ तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहं स्वाहा। इदं श्रियैदं नमः। ॐ अश्वपूर्वा प्रथमद्याम् हस्तिनाद प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् स्वाहा। इदं श्रियैदं नमः। ॐ कां सोऽश्विनां हिरण्यप्रागार आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं स्वाहा। इदं श्रियैदं नमः। ॐ चन्द्रां प्रभासय यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाभुदारा तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे स्वाहा। इदं श्रियैदं नमः। ॐ आदित्यवर्णे तपसो निजातो वनस्पतिः तस्य फलानि तपसा नुदन्तु मायान्तरार्याश्च बाह्या लक्ष्मीः स्वाहा। इदं श्रियैदं नमः। ॐ उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे स्वाहा। इदं श्रियैदं नमः। ॐ अलक्ष्मीनाशयाम्यहम् स्वाहा। इदं श्रियैदं नमः। ॐ गन्धद्वारां दुरादर्शां नित्यपुष्टां ईश्वरिकं सर्वभूतानां त्वामिहोपह्वये श्रियं स्वाहा। इदं श्रियैदं नमः। ॐ मनसः काममातो वाचः सत्यमशीमहि रूपमन्नस्य मयि श्रीश्रयतं यशः स्वाहा। इदं श्रियैदं नमः। ॐ कर्णमेन प्रजा भूता मयि सम्भव कर्णमा श्रियं वासय मे कुले मातरं पद्ममालिनीं स्वाहा। इदं श्रियैदं नमः। ॐ आपसृजन्तु स्निग्धानि चित्ते तव समे गृहे निज देवी मातरं श्रियं वासय मे कुले स्वाहा। इदं श्रियैदं नमः। ॐ आर्द्रां पुष्करिणीं पुष्टिं विघ्नलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा। इदं श्रियैदं नमः। ॐ। श्वेतां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। स्वाहा। इदं श्रियैदं नमः। ॐ तां महावह जातवेदो लक्ष्मीमनकामिनीं यस्यां हिरण्यं विकोधं गावो दास्योष्णे विन्देयं पुरुषाणहं। स्वाहा। इदं श्रियैदं नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। स्वाहा। इदं श्रियैदं नमः। ॐ स्वाहा। इदं विष्णवेदं नमः। ॐ स्वाहा। ॐ स्वाहा। नमः। अथ भगवान रामचंद्र निर्मित नरसिंह पंचामृत स्तोत्रम्। मूलमंत्र अस्ति इदं लक्ष्मी नरसिंहाभ्याम इदं नमः। हरिः ॐ। अहोबलं नारसिंहं गत्वा कामप्रतापवान् नमस्कृत्य श्रीनृसिंहं अष्टोचिकमलापतिम्। स्वाहा। ॐ गोविन्द केशव जनार्दन वासुदेव विश्वेश्वर विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्टाक्ष नरसिंहाच्युत नारायण सिंहो नमस्ते। स्वाहा। ॐ देव समाख्या गन्धर्व विद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नरसिंहं शरणं गतोऽस्मि। स्वाहा। ॐ वेदान् समस्तान् खलु शास्त्रगर्भान् विद्यां बलं कीर्तिमतिं च लक्ष्मीं यस्य प्रसादात् पुरुषा लभन्ते तं नारसिंहं शरणं गतोऽस्मि। स्वाहा। ॐ ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणौ सोमरुतां पतिश्च चन्द्रार्कवायुमरुताश्च त्वं एवं त्वां सततं नतोऽस्मि। स्वाहा। इदं लक्ष्मी ॐ स्वप्ने जगतावशेषं स्राता च हन्ता विभुदुर्प्रभे प्रभेभ्यः त्राता त्वमेका त्रिविधो विभिन्न तं त्वां नृसिंहं सततं नतोऽस्मि। स्वाहा। ॐ इति स्तुत्वा रघुश्रेष्ठः पूजयामास तं हरिं पुष्पवृष्टिपपदाशु तस्य दीपस्य मूर्धनि। स्वाहा। ॐ राघवेण कृतं स्तोत्रं पञ्चामृतमनुत्तमं पठन्ति ये द्विजावर्याः तेषां स्वर्गस्तु शाश्वतः। स्वाहा। ॐ भूः स्वाहा इदं विश्ववेदं नमः। ॐ भुवः स्वाहा इदं नमः। ॐ स्वः स्वाहा इदं नारायणाय नमः। ॐ भूर्भुवः स्वः स्वाहा इदं अनन्ताय नमः। ॐ गोविंद गोविंद गोविंद। ॐ तत्सत्। अद्य मधुसूदन मासे गौरपक्षे चतुर्दशी तिथौ नरसिंह नवरात्रि उपलक्ष्ये नरसिंह होमं कर्मणि यत्किञ्चित् वैगुण्यं जातं तद्दोष प्रशमाय श्रीकृष्ण स्मरणं पूर्वकं सात्यायन होमं वयं करिष्यामहे। ॐ विदुरामाग्नेयः गच्छ अग्ने त्वं विदुरामासि श्री विष्णुस्ते जये वायम्। ॐ कृष्णो वै सच्चिदानन्दगणः कृष्णादिपुरुषः कृष्णः पुरुषोत्तमः कृष्णो मूलम् कृष्णचक्रवैकार्यः कृष्णाकाशं क्रीडाधीशमुखप्रभुपूज्यः कृष्णो नादिस्तस्मिन्नरान्तान्तर्बाह्ये ब्रह्मङ्गलं कल्पते कृति। ॐ अग्निं दूरं पुरोराजे अग्रवापृते देवानं आचारयातिह इहैवान्वितारो जातवेदाः हेभ्यो हव्यं वाहतु प्रजानन्। ॐ इदं विष्णुर्विचक्रमे वेदानि ददे पदं समूढमस्य पादं दुरे। ॐ शान्ति शान्ति शान्तिः। ॐ भूः स्वाहा इदं विष्णवे नमः। ॐ भुवः स्वाहा इदमच्युताय नमः। ॐ स्वः स्वाहा इदं नारायणाय नमः। ॐ भूर्भुवः स्वः स्वाहा इदं नारायणाय नमः। ॐ वायुनोच्युतैर्ये स्वाहा इदं विष्णवे नमः। ॐ वायुनोच्युतैर्ये स्वाहा इदं विष्णवे नमः। ॐ यज्ञं पाहि हरिर्विभो स्वाहा इदं विष्णवे नमः। ॐ यज्ञं पाहि श्रीपदे स्वाहा इदं विष्णवे नमः। ॐ वायुनोऽनन्तरेकया वायुर्द्वितीयया वायुर्जं द्वितीयया वायुर्विश्वतश्रीर्विष्णु स्वाहा इदं विष्णवे नमः। ॐ पुनर्गुरुजानि वर्धस्व पुनर्विष्णु ईशायुष पुनर्नपायगुंवसः स्वाहा इदं विष्णवे नमः। ॐ सहरय्यानि वर्धस्व विष्णुर्बिम्बस्वधाराय विश्वस्य विश्वतस्परि स्वाहा इदं विष्णवे नमः। ॐ अज्ञातैर्यज्ञस्य क्रियते मितो विष्णो तदस्य कल्पयत्वं विवेताय ततम् स्वाहा इदं विष्णवे नमः। ॐ प्रजापते विष्णुर्नप्रभेदान्यो विश्वा जातानि परिता बभूव यत्कामस्ते व्योमस्तन्नो असुरयं स्यामप्रयोरयिणाम् स्वाहा इदं विष्णवे नमः। ॐ भूर् स्वाहा इदं विष्णवे नमः। ॐ नमः। ॐ स्वाहाय नारायणाय नमः। ॐ भूर्भुवः स्वाहाय नमस्ताय नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। स्वाहा इदं गुरवे इदं नमः। ॐ श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपं कदा मह्यं ददाति स्वपदान्तिकम्। स्वाहा इदं नाथाचार्याय नमः। ॐ वन्देऽहं श्रीगुरुं श्रीरामं श्रीगुरुं वैष्णवांश्च श्रीरूपं साद्वैतं सावधूतं वैरणसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादं सहगणललिता श्रीविशाखान्वितांश्च। स्वाहा इदं गुरुगौराङ्गराधा कृष्ण सर्ववैष्णवदत्तेभ्यः इदं नमः। ॐ हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिकान्त राधाकान्त नमस्तुते। स्वाहा इदं कृष्णाय इदं नमः। ॐ तप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। स्वाहा इदं राधिकाय इदं नमः। ॐ वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। स्वाहा इदं सर्वं वैष्णवेभ्यो नमः। ॐ जय श्री कृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द। स्वाहा इदं पञ्चतत्त्वाय नमः। ॐ हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। इदं राधा कृष्णाभ्यामिदं नमः। ॐ स्वाहा इदं विष्णवे इदं नमः। ॐ भुवः स्वाहा इदं रुद्राय इदं नमः। ॐ स्वः स्वाहा इदं नारायणाय इदं नमः। ॐ भूर्भुवः स्वः स्वाहा इदं ब्रह्माय इदं नमः। ॐ प्रभो वागीशो वाचं नश्यतो। ॐ अनन्तान् मम स्वाहा। ॐ अच्युतान् मम स्वाहा। ॐ सरस्वते मम स्वाहा। ॐ अक्तं विहानाम्यन्तु वयः। ॐ अक्तं विहानाम्यन्तु अक्तं विहानाम्यन्तु वयः। ॐ वैष्णवानाम् अधिपते विष्णो रुद्रस्तन्तिचरो वृषः पशूनस्माकं माहि गञ्जे तदस्तु स्वाहा। पूर्णाहुति सभी भक्तों से निवेदन है अपने अपने स्थानों पर खड़े हो जाएं। ओम। ॐ नमो ब्रह्मणे देवाय गौब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। स्वाहा। इदं कृष्णाय इदं नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ भूर्भुवः स्वः तया सदा वेदसखा तया सचिष्टया धृता। ॐ भूर्भुवः स्वः तस्मात् सत्यो ॐ भूर्भुवः स्वः ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति अंतरिक्षं शान्ति पृथिवी शान्ति आपः शान्ति आयुः शान्ति तेजः शान्ति औषधयः शान्ति लोकः शान्तिः ब्राह्मणः शान्तिर्वैष्णवः शान्तिः शान्तिरस्तु धृतिरस्तु। ॐ शान्ति शान्ति शान्तिः। ॐ स्वस्ति नो गोविन्दः स्वस्ति नो अच्युतानन्दो स्वस्ति नो वासुदेवो विष्णुर्दधातु स्वस्ति नो नारायणो नरो वै स्वस्ति नो पद्मनाभः पुरुषोत्तमो दधातु स्वस्ति नो विश्वक्सेनो विश्वेश्वरः स्वस्ति नो ऋषिकेशो हरिर्दधातु स्वस्ति नो वैरातेयो हरिः स्वस्ति नो अञ्जनासुतो हनुर्भागवतो दधातु स्वस्ति स्वस्ति सुमङ्गलेशो महर्षि कृष्ण सच्चिदानन्दगणः सर्वेश्वरेश्वरो दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ अङ्गहीनं क्रियाहीनं विधिहीनं तया भवेत् अस्तु तत्सर्वमचित्तं कृष्णकाष्णप्रसादतः यत्किञ्चित् वैगुणं जातं तत्तोषणसमानाय श्रीकृष्णस्मरणं करोमि। ॐ हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्री श्रीमन् महाप्रभु की जय, श्री श्री पंचतत्व की जय, श्री प्रहलाद नरसिंहदेव भगवान की जय, श्री लक्ष्मी नरसिंहदेव भगवान की जय, श्री रघुपति Hare Krishna, Krishna Krishna, Hare Hare Rama, Rama Rama, Hare Hare. Rama Hare Hare. Krishna Krishna Hare Hare, Hare Rama Rama Hare Hare. Alia Prabhu. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Hare Hare, Hare Rama, Rama Rama, Hare Hare. Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram Ram, Hare Hare. Krishna Krishna, Hare Hare, Hare Ram, Ram Ram, Hare Hare. Hare Krishna, Krishna Rama Rama, Hare Hare, Hare Krishna, Krishna, Hare Rama, Hare Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama. Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare Hare, Hare Rama, Rama Rama, Hare Hare. Jai Radha Madhav, Jai Radha Madhav, Radha Madhav, Jai Radha Madhav. Jaya Gauranitai, Jaya Gauranitai, Gauranitai, Jaya Gauranitai. Jaya Lakshmi. Shri Krishna की गौर भक्तवृंद की श्री श्री राधा कृष्ण गोप की मथुरा वृंदावन धाम की मायापुर नवद्वीप धाम की पुरुषोत्तम तीर्थ जगन्नाथ धाम की जगन्नाथ बलदेव सुभद्रा महाराज की जय जय राधा माधव श्री श्रीमान महाप्रभु की संत भगवान की प्रहलाद नरसिंह भगवान की कलियुग Krishna Krishna Hare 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 Rama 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 Hare Hare. Наша яги закончилась. Надеюсь, что вы почувствуете все те исполнения тех желаний, которые участвовали в этой яге сегодняшней.